श्री गणेशाय नमः। नृसिंहस्तोत्रम्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ते भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहपीडितानां भक्तानाम् अभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंहिताम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। सिंहनादेन महता दिग्दन्ते भयनाशनं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। क्रूरग्रहपीडितानां भक्तानाम् अभयप्रदं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। य इदं पठते नित्यं ऋणमोचनसंहिताम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्। देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवम् श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्री नृसिंहं महावीरं नमामि ऋणमुक्तये। आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं
श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ते भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडितानां भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंहिताम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ते भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये क्रूरग्रहपीडितानां भक्तानाम् अभयप्रदं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंहिताम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात् देवताकार्यसिद्ध्यर्थं सभास्तम्भसमुद्भवं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये लक्ष्म्यालिङ्गितवामाङ्गं भक्तानां वरदायकं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये आन्त्रमालाधरं शङ्ख चक्राब्जायुधधारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये स्मरणात् सर्वपापघ्नं कद्रुजं विषनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये सिंहनादेन महता दिग्दन्ते भयनाशनं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये प्रह्लादवरदं श्रीशं दैत्येश्वरविदारिणं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये
क्रूरग्रहपीडितानां भक्तानाम् अभयप्रदम् श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये वेदवेदान्तयज्ञेशं ब्रह्मरुद्रादिवन्दितं श्रीनृसिंहं महावीरं नमामि ऋणमुक्तये य इदं पठते नित्यं ऋणमोचनसंहिताम् अनृणी जायते सद्यो धनं शीघ्रमवाप्नुयात्।